हरि ओम् नमः सर्वेभ्यः। अद्य श्रीमद्भगवद्गीतायाः प्रथमभागस्य पञ्चमं दिनम्। अग्रिमश्लोकः मलनिर्मोचनं पुंसां जलस्नानं दिने दिने सकृद्गीताम्भसि स्नानं संसारमलनाशनम्। अत्र वाक्यद्वयमस्ति। अत्र यथा तथा इव भवति। यथा दिने दिने पुंसां जलस्नानं मलनिर्मोचनं करोति तथा सकृत् गीताम्भसि स्नानं संसारमलनाशनं करोति इत्येवं तत्र अन्वयः भवितुमर्हति। प्रायशः भवन्तः अर्थम् अवगतवन्तः इत्येव मन्ये। अत्र दिने दिने इत्यनेन प्रतिदिनम् इत्येव अर्थः। पुनः पुंसां मनुष्याणाम् इत्येव अर्थः अत्र। सो यथा अत्र जलस्नानम् अत्र जलेन स्नानम् इत्येव भवति। पुनः मलनिर्मोचनं मलस्य अथवा मलात् निर्मोचनं मलस्य निर्मोचनं उभयथा अपि शक्यते। अत्रापि तत्पुरुषः एव। पुनः जलस्नानम् इत्यत्रापि तत्पुरुषसमासः एव। अतः दिने दिने पुंसां जलस्नानं यथा मलनिर्मोचनं करोति अर्थः अवगतः इति मन्ये। तथा सकृत् एकवारं गीताम्भसि स्नानम् एकवारं गीताजले अथवा गीताजलेन स्नानं क्रियते चेत् तेन संसारमलनाशनं भवति। अस्तु, अत्र गीताम्भसि इत्यत्र पुनः समस्तपदम्। अत्र पुनः गीता अम्बः इति पुनः तत्र तत्पुरुषसमासः एव भवति। अत्र गीता एव अम्बः इति गीता अम्बः इति प्रथम एकवचनान्तं रूपम्। अत्र अम्भस् इति नपुंसकलिङ्ग सकारान्तशब्दः। अतः गीताम्बः इति समस्तपद भवति। पुनः तस्मिन् इति गीताम्भसि इति रूपम्। अतः सकृत् एकवारं गीताम्भसि स्नानं तत्र समाप्तम्। अग्रे संसारमलनाशनं। पुनः संसारः एव मलम् इति तत्र विग्रहः भवति। तत्पुरुषसमासः संसारमल। पुनः संसारमलस्य नाशनम् इति पुनः षष्ठी तत्पुरुषः। अतः संसारमलनाशनम् इति शब्दः। अतः अत्र यथा अस्माभिः लोके प्रतिदिनं जलस्नानं क्रियते मलनिर्मोचनार्थं, तथा एकवारं गीताम्भसि स्नानं क्रियते चेत् तदेव पर्याप्तं संसारमलनाशनार्थम् इति अत्र श्लोकस्य तात्पर्यम्। अत्र पुनः श्लोकः मलनिर्मोचनं पुंसां जलस्नानं दिने दिने सकृत् गीताम्भसि स्नानं संसारमलनाशनम्। अस्तु, thank you all for watching this video online. If there are any questions or clarifications, you can post them on the comment section below. And if you are interested to join the live sessions and if you meet the prerequisites of the course, you can register for the course from the link in the description. If you like this video, please like and share this video with others. And धन्यवादः। वयं पुनः मिलिष्यामः।